श्रीशाकम्भरी कवचम् शक्र उवाच शाकम्भर्यास्तु कवचम् सर्वरक्षाकरं नृणाम् यज्ञकस्याचिदाख्यातं तन्मे कथय सन्मुखा। स्कन्द उवाच शक्र शाकम्भरी दिव्याः कवचं सिद्धिदायकं कथयामि महाभागा शृणु सद्वाशुभावहम्। अस्या श्री शाकम्भरी कवचस्य स्कन्धा ऋषिः शाकम्भरी देवता अनुष्टुप् छन्दः चतुर्विधा पुरुषार्थ सिद्ध्यार्थे जपे विनियोगः। ध्यानं शूलं खड्गं च डमरुं दधानाम भयप्रदां सिंहासनस्थां ध्यायामि देवी शाकम्भरीमहाम्। अथ कवचं शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णो रमे नन्दजः पातु नासिकां पातु पार्वती ओष्ठौ पातु महाकाली महालक्ष्मीश्च मे मुखां महासरस्वती जिह्वां चामुण्डावतु मे हृदां कालकण्ठा सतीकण्ठां भद्रकाली करद्वयां हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी नाभिं मे वतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठं मे नारसिंही च योगीशा पातु मे कटिम् उरु मे पातु वामरुर्जानुनी जगदम्बिका जङ्घे मे चण्डिकां पातु पाद मे पातु शाम्भवी शिरा प्रभृति पादान्तं पातु मां सर्वमङ्गला रात्रौ पातु दिवा पातु त्रिसन्ध्यां पातु मां शिवा गच्छन्तं पातु तिष्ठन्तं शयानं पातु शूलिनी राजद्वारे च कान्तारे खड्गिनी पातु मां पथि संग्रामे संकटे बाधे नद्युत्तारे महावने ब्राह्मणेनात्मशूलस्य पातु मां परमेश्वरी गृहं पातु कुटुम्बं मे पशुक्षेत्रं धनादिकम् योगाक्षी मां च सततं पातु मे वनशङ्करी इतीदं कवचं पुण्यं शाकम्भर्या प्रकीर्तितं यः त्रिसन्ध्यां पठेच्चक्र सर्वापद्भिः समुच्यते तुष्टिं पुष्टिं तथारोग्यं सन्ततिं सम्पदां च सां शत्रुक्षयं समाप्नोति कवच सास्य पाठतः साकिनी डाकिनी भूता बालग्रह महाग्रहाः न सन्ति दर्शनात्रस्ता कवचं पठतस्त्विदां सर्वत्र जयमाप्नोति धनलाभं च पुष्कलं विद्यावाक्पटुतां चापि शाकम्भर्या प्रसादतः आवर्तनसहस्रेण कवच सास्य वासव यद्यत् कामयतीभीष्टं तत्सर्वं प्राप्नुयात् ध्रुवम् इति श्रीस्कन्धपुराणे स्कन्धप्रोक्तं शाकम्भरी कवचं सम्पूर्णम्। ओम।